ओम श्री गुरुभ्यो नमः। ओम श्रीमात्रे नमः। हरिः ओम। अथ श्री राजमातंगी राजश्यामला स्तोत्रम्। मातंगीं मधुपानमत्तनयनां मातंगसञ्चारिणीं कुम्भीकुम्भविवृत्तपीवरकुचां कुम्भादिपात्राञ्चिताम् ध्यायेऽहं मधुमारणैकसहजां ध्यातुः सुपुत्रप्रदां शर्वाणीं सुरसिद्धसाध्यवनिता संसेविता पादुकाम् मातङ्गी महिषादिराक्षसकृतध्वान्तैकदीपो मणिः मन्वादिस्तुतमन्त्रराजविलस सद्भक्तचिन्तामणिः श्रीमत्कौलिकदानहास्यरचना चातुर्यराकामणिः देवी त्वं हृदये वसाद्यमहिमे मद्भाग्यरक्षामणिः जय देवी विशालाक्षी जय सर्वेश्वरी जया जयाञ्जनगिरिप्रख्ये महादेवप्रियङ्करी महाविश्वेशदयिते जय ब्रह्मादिपूजिते पुष्पाञ्जलिं प्रदास्यामि गृहाणकुलनायिके जय मातर्महाकृष्णे जय नीलोत्पलप्रभे मनोहरि नमस्तेऽस्तु नमस्तुभ्यं वशङ्करी जय सौभाग्यदे नृणां लोकमोहिनि ते नमः सर्वैश्वर्यप्रदे पुंसां सर्वविद्याप्रदे नमः सर्वापदां नाशकरीं सर्वदारिद्र्यनाशिनीं नमो मातङ्गतनये नमश्चाण्डालिकामदे नीलाम्बरे नमस्तुभ्यं नीलालकसमन्विते नमस्तुभ्यं महावाणि महालक्ष्मीर्नमोऽस्तु ते महामातङ्गि पादाब्जं तव नित्यं नमाम्यहम् एतदुक्तं महादेव्या मातङ्ग्या स्तोत्रमुत्तमं सर्वकामप्रदं नित्यं यः पठेन्मानवोत्तमः विमुक्तः सकलैः पापैः समग्रं पुण्यमश्नुते राजानो दासतां याति नार्यो दासीत्वमाप्नुयुः दासीभूतं जगत्सर्वं शीघ्रं तस्य भवेत् ध्रुवम् महाकवी भवेद्वाग्भिः साक्षाद्वागीश्वरो भवेत् अचलां श्रियमाप्नोति अनिमाद्यष्टकं लभेत् लभेन्मनोरथान् सर्वान् त्रैलोक्येनापि दुर्लभान् अन्ते शिवत्वमाप्नोति नात्र कार्या विचारणा इति मातङ्गी स्तोत्रम्। हरिः ओम तत्सत्।